यानीध भूतानि समागतानि भूम्मानि वा यानि सर्वेव भूता सुमना भवन्तु अथोऽपि सकच्च सुनन्तु भासितम् तस्माहि भूता निसामेत सव्ये मित्तम् करोथ मानुषीयापजाय पजाय दीवाचरत्तोच च हरन्ती ये बलिम् तस्माहि नेरखथ अपमता यं वित्तम् इधवा वा पुरं वा सुवा यं रतनं प्रणीतम् ननो समं गी तथा गतेन इदं रतनं पणितम् एतेन सच्चेन सुवतीभोतु खयं विरागं अमतं पणितम् यदज्जगा सख्यमुनि समाहितो न तेन समर्थी इदं इदम् पिधम्मे रतनम् पणितम् एतेन सच्चेन सुवत्थीभूतु बुद्ध बुद्धसेटो परिवर्णयी सूचिं समाधिमाना अन्तरीकञयमाहु समाधीनतेन समो न विजति इदम् पिधं मे रतनं पणितम् एतेन सच्चेन सुवतीभूतु ये सद्धा चत्तारी एतानि युगानि होन्ति ते दक्षिणेया सुगतस्य सावका एते सुधिन्नानि महफलानि पि सङ्घे रतनम् पणितम् एतेन सच्चेन सुवती ओतु ये सुप्पयुक्ता मनसा दढेन निकामिनो गौतमशासनं हि ते पतिपत्ता अमतं विगया लद्धा मुधा निभूतिं भुञ्जमाना पि सङ्घे रतनम् पणितम् एतेन सच्चेन सुवथी होतु यथेन्द्रखिलो पथ चतुभी चतुर्भि वातेहि असम्पाकम्पीयो तथ उपमं सपुरिसङ् वदामि यो अर्यसच्चानि अवेच इदं पि सङ्घे रतनम् पणितं एतेन सच्चेन भोतु। ये अर्यसच्चानि विभावयन्ति गम्भीरपये पीते हुन्ति भूसङ्पमत्ता न ते भवन् अठमादियन्ति इदम् पि सङ्घे रतनम् पणितम् एतेन सच्चेन सुवत्थीभोतु स्रहावस्य दसन सम्पदाय तय सुधम्मा जहिता भवन्ति सकाय दिट्ठि विचिकित्सितञ्च सीलबत्तं वापि यदर्थी किञ्चित् चतुःपायैः च चा विप्रमुतो छाभिनानि अबभो कातुम् पि सङ्घे रतनम् पणितम् एतेन सच्चेन सुवथीवतु किञ्चापि शोकम् करोति पापकम् कायेन वाचा उदचेत् सा वा अभो सो तस्य पठिच्छदाय भवतादिठ पदस्य वृत्ता इदं पि सङ्घे रतनम् पणितम् एतेन सच्चेन सुवती होतु वनपगुम्बे यथ पुसितज्ञे गिह्मानमासे पठमस्मिङ्गिम्भे तथा उपमं धर्मवरम् अदेसै निबाणगामि परमङ् हिताय पि बुद्धे रतनं पणितं एतेन सच्चेन सुवतीभूतु वरो वरयो वरदो वराहरो अनुत्तरो दम्पि बुद्धे रतनम् पणितम् एतेन सच्चेन सुवत्थीभूतु क्षीणम् पुराणम् नवनद्धि सम्भवम् विरतचित्तायतिके भवस्मि ते क्षीण बीजा छन्दा निबन्ति धीरा इदं पि सङ्घे रतनम् पणितम् एतेन सच्चेन सुवतीभूतु यानि भूतानि समागतानि भूम्मानि वा यानि वा िखे तथागतं देवमनुस्स बुद्धं बुद्धम् नमः साम सुवथी वोथु यानि धूतानि तथागतं गतम् धम्मं पूजितम् धर्मम् नमसाम होतु यानि धूतानि समागतानि भुम्मानि वायानि वन्तलिके तथागतम् देवमनुस्स संघं नमसाम सुवथी होती साधु साधु साधु